प्रजापति तदा पूज्योतिः सोमृतं ब्रह्म ऊर्ध्वस्वरो यो वेदाश्वरं प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रवृत्तिर्नस्य परस्वयस्तः सर्वदेव नमस्कारः केशवं गच्छति ओम जातवेदस्य सर्वांशो मराति यतो निदहात् वेदः सनः परिषदि विदुराणि विश्वानावे वसिन्धुं दुरिताग्निः तामहिन्वानां तवसात् वरन्तिर्मयि गोचयन्त्रमवदे जुष्टां दुर्गां देवीं शरणमपट्टे सुतरसे नमः अनेकं पादयामयो अस्मास्तवरिदुःखान् विश्वाः भूष्टपुत्रीभवान् भूमिभवान् यशो विश्वानिनो दुर्गः जातवेदस्य दुर्गादिवर्षे अग्नेय त्रिवर्णमसा